अतो ये अस्य सत्त्वानोहं तेभ्यो करन्नमः प्रमुञ्चदन्मनस्वमुभयोरात्मयोज्यां याश्च तेऽस्तैषवपराता भगवो भप अपतत्यदनुष्वकुं सहस्राक्षशते सुधे निशीर्यशिल्यानां मुखा शिवो न सुमना भव विद्यन्दनुक्कबद्धिनो विशल्यो भानभागुम्भुत अनेशन्नश्चेषव आपुरस्य निषङ्गतिः याते एतर्मेडुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वदस्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधाजानादताय धृष्णवे उभाभ्यां मुदते नमो बाहुभ्यां तपदन्भने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अतो युधिष्ठिवारे अस्मिन् निदेहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रय हन्त्याय मनानां पतये नमः रोहिताय स्तपतये वृक्षाणां पतये नमो भुवन्तये वारिवस्कुत ओषधीनां पतये नमो उच्चे नमः सहमानाय निव्याधिना व्याधिनीनां पतये नमो ककुभाय निषङ्घिने स्तेनानां पतये नमो निषङ्घिनि शुधिमच्छभ्यो विस्तृतेभ्यश्च भो नमो नमोऽस्त्यभ्यो विद्युद्भ्यश्च भो नमो नमः आसीनेभ्य शयानेभ्यश्च भो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च भो नमो नमस्तिष्ठभ्यो दावद्भ्यश्च भो नमो नमः सभाभ्यः सभापत्याय च शीभ्याय च नमो ऊर्म्याय च भस्वन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमो पूर्वजाय च वरजाय च नमो मध्यमाय च बगल्भाय च नमो जगन्याय च बुद्ध्याय च नमः स्तोभ्यापतिसर्जाय च नमो याम्याय च क्षेम्याय च नमो उर्वर्याय च कल्याय च नमः श्लोक्याय च वशान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिशवाय च नमः आशुषेनाय च श्रुधाय च नमः शूराय च अभिन्धते च नमो वर्मिणे च परोधिने च नमो भिल्मिने च नेशवे च युधने च नमः स्वायुधाय च सुधन्वने च नमः स्तुत्याय च इन्द्रियाय तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च हर हर अनुकोंडि हर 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 नमः सोमाय च रुद्राय च नमः स्वाम्राय च अरुणाय च नमः शङ्खाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च धूरे वधाय च नमो हन्त्रे च नीयसे च नमो वृक्षेभ्यो ऋकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्याय च कूल्याय च नमः पार्याय प्रतरणाय चोत्तरणाय च नमः आतर्याय च लाध्याय च नमः षष्ट्याय च भेन्याय च नमः सिकत्याख्याय च नमो काट्याय च कक्वरेष्ठाय च नमः हृदयाय च निवेश्याय च नमः पाहुं सव्याय च शुष्क्याय च हरिच्याय च परिमलपत्रपुष्प पंचामृताभिषेकानन्तरदाशक्ति अष्टोत्तरशतनाम पूजां च करिष्ये। ओं नंदिकेश्वराय नमः ब्रह्मरूपिण्ये नमः ओं शिवध्यानपरायणाय नमः ओं तीक्ष्णशृङ्गाय नमः वेदपाधाय नमः विरूपये नमः वृषभाय नमः ओं तुङ्गशैलाय नमः देवदेवाय नमः ओं शिवप्रियाय नमः शिवराजमानसाय नमः नटाय नमः अग्निरूपाय नमः दयप्रियाय नमः सीता चामरधराय नमः ओं वेदांगाय नमः कनकप्रियाय नमः शैलवासावासिने नमः देवाय नमः स्थितपादाय नमः श्रुतिप्रियाय नमः श्वेता पताय नमः नाट्यबन्धनाय नमः ओं किङ्किणीधराय नमः मत्तशृङ्गाय नमः हटकेशाय नमः हेमभूषणाय नमः विष्णुरूपिण्याय नमः पृथ्वीरूपिण्ये नमः निषादाशाय नमः ओं शिववाहनाय नमः गुलिप्रियाय नमः चारुहासाय नमः शृङ्गिने नमः ओं सनातनप्रियाय नमः वेदपाराय नमः मन्त्रपाराय नमः प्रत्यक्षाय नमः करुणाकराय नमः शीघ्राय नमः ललामालिकाम्भाय नमः शिवयोगिने नमः दीपमाग्रापयामि दीपं समर्पयामि धूपमाग्रापयामि धूपं आचमनीयं समर्पयामि भवस्वः तत्सवितुर्वरेण्यं भर्गो शिवं प्रचोदयात् सत्यं तत्त्वम् अर्थं सत्त्वेन परिशिञ्चामि अमृतमस्तु अमृतोऽस्मेदनार्थं यथाशक्ति नन्दीश्वरानुग्रहप्रसादित्यर्थम् अष्टोत्तरशतमपूजानन्तरं नारिकेलनिवेदनं समर्पयामि भोगे फलैः सकर्पूरै नागवल्लिमुक्तासुरसमायुक्तं ताम्बूलं समर्पयामि। हिरण्यपात्रं पूर्णन्ददाति मदव्योसानेति एकदा ब्रह्मणमुपहारते एकदैव यजमान आयुष्येषो दधाति अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो सर्वेभ्यो नमस्ते अस्तु रुद्ररूप
ఓం అఘోరేభ్యో దఘోరేభ్యో ఘోరఘోరతరేభ్యః సర్వేభ్యో సర్వేభ్యో నమస్తే అస్తు రుద్రరూపేభ్యః ఆనందమంగళకర్పూర మంగళనీరాజనం సమర్పయామి. ఈశానः సర్వవిద్యానాం ఈశ్వరः సర్వభూతానాం బ్రహ్మాధిపతి బ్రహ్మణోధిపతి బ్రహ్మ శివో మే కాని చ పాపాని జన్మాంతర్గతాని చ తాని తాని ప్రణశ్యంతి ప్రదక్షిణం పదే పదే పాపోహం పాపకర్మాహం పాపాత్మా పాపసంభవా త్రాహి మాం కృపయా దేవా శరణాగతవత్సల అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారుణ్యభావేన రక్ష రక్షో పరమేశ్వర రక్ష రక్షో నందీశ్వర. నందీశ్వర భగవాన్ కి నందీశ్వర భగవాన్ కి భ్రమరాంబా సమేత శంభులింగేశ్వర స్వామి వారికి హర హర మహాదేవ హర హర మహాదేవ.